சாதித்தருளாய். देवराजगुरुं वन्दे विद्यज्ञानप्रदं शुभम् अंके कवेरकन्यायाका तुंगे भुवनमङ्गले रंगे दाम्नि सुखासीनं वन्दे वरवरं मुनिम् अंके कवेरकन्यायाका तुंगे भुवनमङ्गले रंगे दाम्नि सुखासीनं वन्दे वरवरं मुनिम् मयि प्रविशति श्रीमन्मन्दिरं रङ्गसायिनः पत्युपदाम्बुजं द्रष्टुम् आयान्तम् अविदूरदः सुधानिधिमिव स्वैरस्वीकृतोदक्रविग्रहं प्रसन्नार्कप्रतीकास प्रकाशपरिवेष्टितम् पार्श्वदः पाणिपद्माभ्यां परिगृह्य पवत्प्रियौ विन्यस्यन्दं शनैरङ्घ्रि मृदुलौ वेदिनीतले आम्लानकोमलाकारम् आदाम्रविमलाम्बरम् आपीनविपुलोरस्कम् आजानुभुजभूषणम् मृणालतन्तुसन्तान संस्थानतवलद्विषा शोभितं यज्ञसूत्रेण नाभिबिम्बसनाभिना अम्बोजबीजमालाभिः अभिजादभुजान्तरम् ऊर्ध्वपुण्ड्रैरुपश्लिष्टं कुसितस्थानलक्षणैः काश्मीरकेसरस्तोम कडारस्निग्धरोषिषा कौसेयेन समिन्तानं स्कन्दमूल अवलम्बिना मन्त्ररत्नानुसन्तान सन्ततस्फुरितातरम् मन्त्ररत्नानुसन्तान सन्ततस्फुरितातरम् तदर्थतत्त्वनित्यान सन्नद्धपुलकोत्तमम् स्मयमानमुकाम्बोजम् दयमानत्रिकञ्चलं मयि प्रसादप्रवणं मधुरोदारभासनम् आत्मलाभात् परं किञ्चित् अन्यन्नास्तीति निश्चयात् अङ्गीकर्तुमिव प्राप्तम् अकिञ्चनं विमञ्चनम् भवन्तमेव निरन्ध्रं पश्यन् वर्षेण सेतसा मुने वरवरस्वामिन् मुहुस्त्वामेव कीर्तयन् त्वदन्यविषयस्पर्शविमुखैः अखिलेन्द्रियैः पवेयं पवदुःखानाम् असख्यानाम् अनास्पदम् परेद्युः पक्षिमे यामे यामिं याः समुपस्थिते प्रभुत्य शरणं गत्वा परा गुरुपरम्परा त्यात्वा रगस्य त्रिदयं
तत्त्वयादात्म्य तर्पणं परव्यूहादिकान् पत्युप्रकारान् प्रणिताय च तदप्रत्युषसि स्नात्वा कृत्वा पौर्वाग्निकी क्रियाः यतीन्द्रचरणत्वन्द प्रवणेनैव चेतसा अदरङ्गनिधिं सम्यक् अभिगम्य निजं प्रभुं श्रीनिदानं शनैतस्य सोदयित्वा पदद्वयं प्रत्ययैः प्रियहृदैकाग्रैः प्रेमपूर्वम् उपासितं तत्प्रार्थनानुसारेण संस्कारान् संविधाय मे अनुकम्पापरिवाहैः अभिशेषणपूर्वकम् दिव्यं पदद्वयं दत्वा दीर्घं प्रणमतो मम साक्षात् फलैकलक्ष्यत्व प्रतिपत्तिपवित्रितं मन्त्ररत्नं प्रयच्छन्तं वन्दे वरवरं मुनिम् तदस्सार्तं विनिर्गत्य प्रत्यैः नित्यानपायिभिः श्रीरङ्गमङ्गलं द्रष्टुं पुरुषं कुचकेशयं महदि श्रीमदिद्वारे गोपुरं चतुराननं प्रणिपत्य शनैरन्दक प्रविशन्तं भजामि तं देवी गोदा यतिपतिषडद्वेषिणौ रङ्गशृङ्गं शेनानादो विकटवृषभः श्रीनिधिः सिन्धुकन्या भूमानीला गुरुजनवृदः पूरुषस्येत्यमिश्राम् अग्रे नित्यं वरवरमुने अङ्घ्रियुग्मं प्रपद्ये मङ्गलाशासनं कृत्वा तत्र तत्र यथोचितं ताम्नस्तस्मात् विनिष्क्रम्य प्रविश्य स्वं निकेतनम् अधः श्रीशैलनादार्यनाम्नि श्रीमती मण्टपे ततङ्कृपङ्कजत्वन्व छायामत्यनिवासिनं तत्त्वं दिव्यप्रबन्धानां सारं संसारवैरिणां तत्त्वं दिव्यप्रबन्धानां सारं संसारवैरिणां सरगस्यं विषयाणां नमामि तं तदस्वचरणाम्बोज स्पर्शसम्पन्नसौरभैः पावनैः अत्तिनस्तीर्थैः पावयन्तं भजामि तम् आराध्य श्रीनिधिं पक्षात् अनुयागं विदाय च प्रसादपात्रं मां कृत्वा पश्यन्तं पावयामि तम् तदस्सेदस्समादाय गुरुसे पुष्करे क्षणे तं शिलकरत्वन्तम् उपविष्टम् उपक्वरे
अब्जासनस्त्वम् अवदादसुजातमूर्तिम् आमीलिदाक्षम् अनुसंहितमन्त्ररत्नम् आनन्द्रमौलिभिः उपासितम् अन्तरङ्गैः नित्यं मुनिं वरवरं निपृतो भजामि। तदसुभाश्रये तस्मिन् निमग्नं निपृतं मनः तदसुभाश्रये तस्मिन् निमग्नं निपृतं मनः यतीन्द्रचरणं तत्त्वं यतमानं नमामि तं यतीन्द्रप्रवणं कर्तुं यतमानं नमामि तं। यस्तुतिं यदिपदि प्रसादिनीं व्याजकार यदिराजविंशतिं तं प्रपन्नजनसाधकाम्बुदं नौमि सौम्यवरयोगिपुङ्गवम्। श्रीमाधवाङ्घ्रिजलजत्वय नित्यसेवा प्रेमाविलासय पराङ्कुशपादभक्तं कामादिदोषहरमात्मपदाश्रितानां रामानुजं यतिपदिं प्रणमामि मूर्तना। श्रीमाधवाङ्घ्रिजलजत्वय नित्यसेवा प्रेमाविलासय पराङ्कुशपादभक्तं कामादिदोषहरमात्मपदाश्रितानां रामानुजं यतिपदिं प्रणमामि मूर्तना। श्रीरङ्गराजशरणाम्बुजराजहंसं श्रीमत्पराङ्कुशपदाम्बुजभृङ्गराजं श्रीपट्टनादपरकालमुखाब्जमित्रं श्रीवत्ससिंहचरणं यतिराजमीडे। वाचा यतीन्द्रमनसा वपुषा सयुष्मत् पादारविन्दयुगलं भजतां कुरूणां पूरादिनादकुरुकेशमुखात्य पुंसां पादानुचिन्तनपरः सततं पवेयं। नित्यं यतीन्द्र तव दिव्यवपुस्मृतौ मे शक्तं मनो भवतु वाक्पुनकीर्तनेशौ। कृत्यञ्च दाशकरणेषु करत्वयस्य वृत्यन्तरेस्तु विमुखं करणत्रयञ्च अष्टाक्षराख्यमनुराजपदत्रयात् निष्ठां ममात्र विदरात्य यतीन्द्रनाद। शिष्टाक्र खण्डजनसेव्य पवत्पदाब्जे कृष्टास्तु नित्यमनुभूय ममास्य बुद्धिः। अल्पाभिमेन भवतीय पदाब्ज भक्तिः शब्दादिभोगऋषिरन्वहमेततेह मत्पापमेव हि निदानमुमस्य नान्यत् तत्त्वारयार्य यतिराजतयैव सिन्धो। भृत्यापसुर्नरवपुस्त्वगमीदृशोऽपि श्रुत्यादिसिद्धनिखिलात्मगुणाश्रयेयम् इत्यादरेण कृतिनोऽपि मितप्रवक्तुम् अत्यापि वञ्चनपरोऽत्र यतीन्द्रवर्ते। दुःखावहोगमनिशं तव दुष्टचेष्टः शब्दादिमोहनिरतक्षरणागदाख्यः त्वत्पादभक्त इव चिष्टजनौघमत्ये मिथ्यासरामि यदिराज तदोऽस्मि मूर्खः। नित्यं त्वहं परिभवामि कुरुञ्च मन्त्रं तद्देवतामपि न किञ्चिदहो पिबेमि। इत्थं षडोऽप्यषडवत्पवतीय सङ्गे कृष्टाक्षरामि यदिराज तदोऽस्मि मूर्खः। आहन्त हन्त मनसा क्रियया च वाचा योऽहं सरामि सततं त्रिविधापचारान्। सोऽहं तव प्रियकर प्रियकृत्वदेव कालं नयामि यदिराज तदोऽस्मि मूर्खः। पापे कृते यति भवन्ति पयानुताप फलज्जाः पुनः करणमस्य कथं कटेत। मोहेन मेन भवतीय पयादिलेशः
तस्मात् पुनः पुनरहं यतिराज कुर्वे अंतर्बहिः सहलवस्तुषु सन्तमीशम् अन्तःपुरस्थितमिवाहमवीक्षमाणः कन्तर्पवस्य हृदयः सततं भवामि हन्तत्वदग्रगमनस्य यतीन्द्रनार्हः तापत्रयी जनितदुःखनिपातिनोऽपि तेकस्थितो मम रुचिस्तु न तन्निवृत्तो एतस्य कारणमहो मम पापमेव नादत्वमेव हरदत्यधिराज शीघ्रं वाचामहोचर महागुणदेशिकाक्रिय पूरादिनादकथिता किल नैच पात्रम् येषोऽहमेव न पुनर्जगदीदृशस्तत् रामानुचार्य करुणैव मत्कदिस्ते शुद्धात्मयामुनकुरुत्तमपूर्णाद पट्टाख्यदेशिकवरोत्त समस्तनैच्यम् अत्याचचं कुचितमेव मयि लोके तस्मात् यतीन्द्रकरुणैव मत्कदिस्ते शब्दादिभोगविषया ऋषिरस्मदीया नष्टा भवद्विह भवत्यतीन्द्रना यतीन्द्र त्वद्दासदासकरणा चरमावदव्यः त्वद्दासदैकरसदा विरदा ममास्तु श्रुत्यक्रवेत्य निज दिव्यगुणस्वरूपः प्रत्यक्षदामुपह उपहदस्विहरङ्गराजः वक्ष्यः सदा भवति ते यतिराज तस्मात् सक्तक्षकीयजनपापविमोचने त्वं कालत्रयेऽपि करणत्रयनिर्मिताति पापक्रियस्य चरणं भगवत्समैव सा सत्त्वयैव कमला रमणेत्पितायत् क्षेमस्य एव हि यतीन्द्रपवश्रितानां श्रीमन्यतीन्द्र तव दिव्यपदाब्जसेवा श्रीशैलनाथकरुणा परिणामदत्तां तामन्वहं मम विवर्तय नाथ तस्याः कामं विरुद्धमखिलं च निवर्तयत्वं विज्ञापनं यदि गमस्त्य विज्ञापनं यदि गमस्मम मम हीनम् अंगीकुरुष्व यतीन्द्र यतिराज तयाम्बुरासे अज्ञोयमात्मगुणलेश विवर्जितच्च तस्मात् अनन्यचरणौ भवतीति मत्वा इति यतिकुलदुर्यमेतमानैः इति यतिकुलदुर्यमेतमानैः श्रुतिमधुरैरुदितैः प्रहर्षयन्तं श्रुतिमधुरैरुदितैः प्रहर्षयन्तं वरवरमुनिमेव चिन्तयन्ति वरवरमुनिमेव चिन्तयन्ति मदिर्यमेदिनिरत्ययं प्रसादं मदिर्यमेदिनिरत्ययं प्रसादम् अधकोष्ठीकरिष्ठानाम् अधिष्ठाय सुमेधस वाक्यालङ्कृति वाक्यानां व्याख्याधारं नमामि तम् सायन्तनं तदकृत्वा सम्यगाराधनं हरेः स्वैरालापैः शुभैः श्रोतृनन्तयन्तं नमामि तम् ततः कनकपर्यङ्गे तरुणत्युतौ मणित्युतौ विशालविमलक्लक्ष्ण तुङ्गदूलोसनोज्ज्वले समग्रसौरभोत्कार निरन्तरदिगन्तरे सोपताने सुखासीनं सुकुमारे
वरासने उन्मीलद्पद्मगर्भद्युतितलमुपरि क्षीरसङ्कातकौरं राकाचन्द्रप्रकाशप्रचुरनगमनित्योदविद्योदमानम् अङ्गुल्यग्रे सुकिञ्चिन्नतम् आतिमृदुलं रम्यजामातृयोगी दिव्यं तत्पादयुग्मं विशद् शिरसि मे देशिकेन्द्रो दयालुः त्वं मे बन्धुः त्वमसि जनकः त्वं सखा देशिकस्त्वं विद्यावृत्तं सुकृतमतुलं वित्तमप्युत्तमं त्वम् आत्मा शेषी भवसि भगवन् आन्तरस्सासिदा त्वं यत्त्वा सर्वं वरवरमुने यद्यदात्मानुरूपम् अग्रे पक्षात् उपरि परितौ भूतलं पार्श्वतो मे मौलौ वक्त्रे वपुषि सकले मानसाम्पूर्के च तर्षं वरवरमुने दिव्यमङ्घ्रिद्वयं ते नित्यं मज्जन् अमृतजलतौ निस्तरेयं भवाप्तिम् कर्मादीने वपुषि कुमतिः कल्पयन्नात्मभावं दुःखे मग्नः किमिति सुशिरं दूयते जन्तुरेशः सर्वं त्यक्त्वा वरवरमुने सम्प्रति त्वत्प्रसादात् दिव्यं प्राप्तुं तव पदयुगं देहि मे सुप्रभातम् या वृत्तिर्मनसि मम सह जायतां संस्मृतिस्ते यो जल्पः स भवतु विभो नाम संकीर्तनं ते या चेष्टा वपुषि भगवन् सा भवेत् मङ्गलं ते सर्वं भूयात् वरवरमुने सम्यगाराधनं ते अपगतमतमानैः अन्तिमोपायनिष्ठैः अधिगतपरमार्थैः अर्थकामानपेक्षैः निखिलजनसुकृतिः निर्जितक्रोधलोभैः वरवरमुनिभृत्यैः अस्तु मे नित्ययोगः इति स्तुतिनिबन्धेन सूसितस्वमनीषितां प्रत्यां प्रेमात्रयादृष्ट्या चिञ्चन्तं चिन्तयामि तम् अदप्रत्याननुज्ञाप्य कृत्वा सेदसुभाश्रये शयनीयं परिगृह्य शयानं संस्मरामि तं दिनचर्यामिमां दिव्यां रम्यजामातृयोगिनः भक्त्या नित्यमनुध्यायन् प्राप्नोति परमं पदं दिनचर्यामिमां दिव्यां रम्यजामातृयोगिनः भक्त्या नित्यमनुध्यायन् प्राप्नोति परमं पदम् साम्यर्घ्यपत्रो विवेशनं सान्त्वनवालममित्रो विवेशनं आचार्य